मधुद्यौरस्तु नः पिता मधुमानो वनस्पतिर्मधुमा अस्तु सूरजः माध्वीर्गावो मधुस्नानं समर्पयामि मधुस्नानान्ते शुद्धो दक्षिणानं समर्पयामि ॐ अपागुंरसमुद्भवाय स गुंसूर्ये सन्तगुंसमाहितं रसस्यजो रसस्तं वो गृह्णाम्युतममुपयाम गृहेतोऽसीन्द्राय तवाजिष्टं गृह्णामि कतेजो जुष्टातमं शर्करास्नानं समर्पयामि शर्करास्नानान्ते शुद्धो दक्षिणानं समर्पयामि पञ्चनद्यः सरस्वतीमभियन्ति सुस्रौ ततः सरस्वती तु पञ्चधासो देशे भवत सरिता पञ्चामृतस्नानान्ते शुद्धो दक्षिणानं समर्पयामि ॐ गन्धर्वस्वा विश्वा वसुः परिदधातु विश्वस्यारिष्ट्यै जजमानस्य शकनिरेड ईडिताः गन्धो दक्षिणानं समर्पयामि गन्धो दक्षिणानान्ते समर्पयामि अतमहाभिषेकम् हरिः ॐ ॐ भूं भुवा ॐ स्वाहा ॐ नमस्ते रुद्रमन्यव उतूतैखवे नमः बाहुभ्यां नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तयानस्तनवासन्तमया गिरिसन्तान् सेहे जामि घुङ्गिरिसन्तहस्ते विवृगस्तवे शिवाङ्गिरित्रताङ्कुरुमाहि गुङ्गसेहे पुरुषं जगता शिवेन वचसा वदामसे जथा नः सर्वमि जगदक्ष्मगुंसुमना सता अधिवोचदधिवक्ता प्रथमो दैव्यो विगगाहि स सर्वाञ्जं भयं सर्वाश्च जातु धान्यो परासुवा असोजस्ताम्रो अरुणौ तब्रुः सुमङ्गलः चैनगुंरुद्र अभितो दिक्षु सरिताः सहस्रसु वैखा असोज वस्रपतिनीलग्रीवो विलोहितः उतैनं गोप अदृत्रान्नुदहार्जः सदृष्टो मृडयाति नः नमोऽस्तु नीलग्रीवाय यमीडुखे अथोजे अस्य सतवारोहन्तेभ्यो करन्नमः ब्रह्मुञ्च धनवनस्त्वमुभयो रात्न्योर्जामाजाश्च ते भगवौ वपा विजयन्दनुः कपर्दिनो विशल्यो बाणवा उता अनिसन्नस्य जायिखवा सुमना भवा नमस्त आयुधाय नातताय कृष्णवे उवाभ्यामुतते नमो बाहुव्यान्दवदनमने मानो महन्तमुतमानो क्षन्तमुतमानौक्षतं मानो वदीहे पितरमोतमातरं मानः प्रियास्तन्वो मानस्तोके तनये मानायिमानो गोकुमानो स्वे घोरीरिकः मानो वीरानुद्रभामिनो वदेरे हविकमन्तः त्र्यम्बकमजजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् नमः सम्भवाय च मयोभवाय च नमः शङ्कराय च नमः शिवाय च शिवतराय च महाभिषेकं समर्पयामि।